अथ चतुस्सप्ततितमोऽध्यायः। श्रीशुक उवाच एवं युधिष्ठिरो राजा जरासन्धवधं विभोः कृष्णस्य चानुभावं तं श्रुत्वा प्रीतस्तमब्रवीत्। युधिष्ठिर उवाच ये स्युस्त्रैलोक्यगुरवः सर्वे लोकमहेश्वराः वहन्ति दुर्लभं लब्ध्वा शिरसैवानुशासनं स भवानरविन्दाक्षो दीनानामीशमानिनां धत्तेऽनुशासनं भूमंस्तदत्यन्तविडम्बनं न ह्येकस्याद्वितीयस्य ब्रह्मणः परमात्मनः कर्मभिर्वर्धते तेजो ह्रसते च यथा रवेः न वै ते जितभक्तानां ममाहमिति माधव त्वं तवेति च नानाधीः पशूनामिव वैकृता। श्रीशुक उवाच इत्युक्त्वा यज्ञिये काले वव्रे युक्तान् सरुत्विजः कृष्णानुमोदितः पार्थो ब्राह्मणान् ब्रह्मवादिनः द्वैपायनो भरद्वाजः सुमन्तुर्गौतमोऽसितः वसिष्ठश्च्यवनः कण्वो मैत्रेयः कवशस्त्रितः विश्वामित्रो वामदेवः सुमतिर्जैमिनिः क्रतुः पैलः पराशरो गर्गो वैशम्पायन एव च अथर्वा कश्यपो धौम्यो रामो भार्गव आसुरिः वीतिहोत्रो मधुच्छन्दा वीरसेनो कृतव्रणः उपहूतास्तथा चान्ये द्रोणभीष्मकृपादयः धृतराष्ट्रः सहसुतो विदुरश्च महामतिः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा यज्ञदिदृक्षवः तत्रेयुः सर्वराजानो राज्ञां प्रकृतयो नृप ततस्ते देवयजनं ब्राह्मणाः स्वर्णलाङ्गलैः कृष्ट्वा तत्र यथाम्नायं दीक्षयाञ्चक्रिरे नृपम् हैमाः किलोपकर्णा वरुणस्य यथा पुरा इन्द्रादयो लोकपाला विरिञ्च भवसंयुताः सगणाः सिद्धगन्धर्वा विद्याधरमहोरगाः मुनयो यक्षरक्षांसि खगकिन्नरचारणाः राजानश्च समाहूता राजपत्न्यश्च सर्वशः राजसूयं समीयुस्म राज्ञः पाण्डुसुतस्य वै मेनिरे कृष्णभक्तस्य सूपपन्नमविस्मिताः अयाजयन् महाराजं याजकादेव वर्चसः राजसूयेन विधिवत् प्राचेतसमिवामराः सौत्ये हन्यवनीपालो याजकान् सदसस्पतीन् अपूजयन् महाभागान् यथावत्सु समाहितः सदस्याग्र्यार्हणार्हं वै विमृशन्तः सभासदः नाद्यगच्छन्ननैकान्त्यात् सह देवस्तदा ब्रवीत् अर्हति ह्यच्युतः श्रैष्ठ्यं भगवान् सात्वतां पतिः एष वै देवताः सर्वा देशकालधनादयः यदात्मकमिदं विश्वं क्रतवश्च यदात्मकाः अग्निराहुतयो मन्त्राः सांख्यं योगश्च यत्परः एक एवाद्वितीयोऽसा वै तदात्म्यमिदं जगत् आत्मनात्माश्रयः सभ्याः सृजत्यवति हन्त्यजः विविधानीह कर्माणि जनयन् यदवेक्षया ईहते यदयं सर्वः श्रेयो धर्मादिलक्षणं तस्मात् कृष्णाय महते दीयतां परमार्हणम् एवं चेत् सर्वभूतानामात्मनश्चार्हणं भवेत् सर्वभूतात्मभूताय कृष्णायानन्यदर्शिने देयं शान्ताय पूर्णाय दत्तस्यानन्त्यमिच्छता इत्युक्त्वा सह देवो भूत्तूष्णीं कृष्णानुभाववित् तच्छ्रुत्वा तुष्टुः सर्वे साधु साध्विति सत्तमाः श्रुत्वा द्विजेरितं राजा ज्ञात्वा हार्दं सभासदां समर्हयद्धृषीकेशं प्रीतः प्रणयविह्वलः तत्पादावनिज्यापः शिरसा लोकपावनीः सभार्यः सानुजामात्यः सकुटुम्बो वहन्मुदा वासोभिः पीतकौशेयैर्भूषणैश्च महाधनैः अर्हयित्वाश्रुपूर्णाक्षो नाशकत्समवेक्षितुम् इत्थं सभाजितं वीक्ष्य सर्वे प्राञ्जलयो जनाः नमो जयेति नेमुस्तं निपेतुः पुष्पवृष्टयः इत्थं निशम्यदमघोषसुतस्वपीठादुत्थाय कृष्णगुणवर्णनजातमन्युः उत्क्षिप्य बाहुमिदमाह सदस्यमर्षि संश्रावयन् भगवते परुषाण्यभीतः ईशो दुरत्ययः काल इति सत्यवती श्रुतिः वृद्धानामपि यद्बुद्धिर्बालवाक्यैर्विभिद्यते यूयं पात्रविदां श्रेष्ठा मामन्ध्वं बालभाषितं सदसस्पतयः सर्वे कृष्णो यत्सम्मतोर्हणे तपोविद्याव्रतधरान् ज्ञानविध्वस्तकल्मषान् परमर्षिन् ब्रह्मनिष्ठान् लोकपालैश्च पूजितान् सदस्पतिनतिक्रम्य गोपालः कुलपांसनः
यथा काकः पुरोडाशं सपर्यां कथमर्हति वर्णाश्रमकुलापेतः सर्वधर्मबहिष्कृतः स्वैरवर्ती गुणैर्हीनः सपर्यां कथमर्हति ययाति नैषां हि कुलं सप्तं सद्भिर्बहिष्कृतं वृथा पानरतं शश्वत्सपर्यां कथमर्हति ब्रह्मर्षिसेवितान् देशान् हित्वैते ब्रह्मवर्चसं समुद्रं दुर्गमाश्रित्य बाधन्ते दस्यवः प्रजाः एवमादीन्य भद्राणि बभाषे नष्टमङ्गलः नोवाच किञ्चित् भगवान् यथा सिंहः शिवारुतं भगवन्निन्दनं श्रुत्वा दुस्सहं तत्सभासदः कर्णौ पिधाय निर्जग्मुः शपन्तश्चेदीपं रुषा निन्दां भगवतः शृण्वंस्तत्परस्य जनस्य वा ततो नापैति यस्सोऽपि यात्यधः सुकृताच्युतः ततः पाण्डुसुतः क्रुद्धा मत्स्यकैकयसृञ्जयाः उदायुधाः समुत्तस्थुः शिशुपालजिघांसवः ततश्चैद्यस्त्वसम्भ्रान्तो जगृहे खड्गचर्मणि भर्त्सयन् कृष्णपक्षीयान् राज्ञः सदसि भारत तावदुत्थाय भगवान् स्वान्निवार्य स्वयं रुषा शिरः क्षुरान्तचक्रेण जहारापततो रिपोः शब्दः कोलाहलोऽप्यासीत् शिशुपाले हते महान् तस्यानुयायिनो भूपा दुद्रुवुर्जीवितैषिणः चैद्यदेहोत्थितं ज्योतिर्वासुदेवमुपाविशत् पश्यतां सर्वभूतानामुल्केव भुवि खाच्युता जन्मत्रयानुगुणित वैरसंरब्धया धिया ध्यायंस्तन्मयतां यातो भावो हि भवकारणम् ऋत्विग्भ्यः स सदस्येभ्यो दक्षिणां विपुलामदात् सर्वान् सम्पूज्य विधिवच्चक्रे वभृतमेकराट् साधयित्वा क्रतुं राज्ञः कृष्णो योगेश्वरेश्वरः उवास कतिचिन्मासान् सुहृद्भिरभियाचितः ततोऽनुज्ञाप्य राजानमनिच्छन्तमपीश्वरः ययौ सभार्यः सामात्यः स्वपुरं देवकीसुतः वर्णितं तदुपाख्यानं मया ते बहुविस्तरं वैकुण्ठवासिनोर्जन्म विप्रशापात् पुनः पुनः राजसूयावभृत्येन स्नातो राजा युधिष्ठिरः ब्रह्मक्षत्रसभामध्ये शुशुभे सुरराडिव राज्ञा सभाजिताः सर्वे सुरमानवखेचराः कृष्णं क्रतुं च शंसन्तः स्वधामानि ययुर्मुदा दुर्योधनमृते पापं कलिं कुरुकुलामयं यो न सेहे श्रियं स्फीतां दृष्ट्वा पाण्डुसुतस्य तां य इदं कीर्तयेद्विष्णोः कर्म चैद्यवधादिकं राजमोक्षवितानं च सर्वपापैः प्रमुच्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे शिशुपालवधो नाम 74तमोऽध्यायः।